शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तु ते। पाण्डित्यं परमेश्वरि स्तुतिविधौ नैवाश्रयं ते गिरां वैरिञ्चान्यपि गुम्फनानि विगलद्गर्वाणि सर्वाणि ते स्तोतुं त्वां परिफुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः तापिञ्छस्तबकत्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमो मुषे पुररिपोर्वामाङ्कसीमाजुषे कम्पातीरम् उपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे। ये सन्ध्या अरुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्दूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माम् अमी पायासुः परमेश्वर प्रणयिनी पादोद्भवः पांसवः कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामारेरनुरागसिन्धुम् अधिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षीण पराक्रमप्रकटनं सम्भावयन्तीदृशा श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शान्तरा वामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनामानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्थमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्ना सङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् काळिन्दीलहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसिज प्रागल्भ्यनाडिं धमैः कम्पातीरचरैः घनस्तनभरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजस्सञ्चयपाटवेन किरणान् उष्णज्युतेर्मुष्णति काञ्चीमध्यगतापि दीप्तिजननी विश्वान्तरे जृम्भते काचित् चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचां च यैर्भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोः नेत्रत्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित् कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनी
नीकास्य वाग्वैभवं श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेराकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीं निकापि तटिनी कारुण्यपाथोमयी ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भाविके रेखायत्कचसीं निशेखरदशां नैशाकरी गाहते औन्नत्यं मुहुरेति येन समहान् मेना सखः सानुमान् कम्पातीरविहारिणा सशरणाः तेनैव धाम्ना वयम् अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोः बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन् मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन् काञ्चीसीं निचकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं अनिशं काञ्चीपुरे खेलनं कालायच्छवितस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्योष्मणखम्पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेद् अम्बिके तन्वानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अंहोवं च न चुञ्चु किञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छ विपाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवनी वैरागमप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्यां चिता काञ्ची सीमनि कामिनी विजयते काचिद् जगन्मोहिनी यस्मिन्नम्ब भवत्कटाक्षरजनी मन्देऽपि मन्दस्मिता ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनं द्राक्षामाक्षिकमाधुरी मदभरा व्रीडाकरी वैखरी कामाक्षि स्वयम् आतनोत्यभिश्रुतिं वामे क्षणेव क्षणम् काळिन्दी जलकान्तयस्मितरुचि स्वर्वाहिनी पाथसी प्रौढध्वान्तरुचः स्फुटा अधरमहो लौहित्यसन्ध्योदये माणिक्योपलकुण्डलां सुशिखिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षिराजं तिते कळकळरणत्काञ्ची काञ्ची विभूषणमालिका कचभरलसच्चन्द्र चन्द्रावतं सधर्मिणी कविकुलगिरस्रावं स्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनोभवजित्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्ची भूषे कटाक्षतरङ्गितं भ्रमरितसरित्कूलः नीलोत्पलप्रभया अभया नतजनतमः खण्डी तुण्डीरसीं निविजृम्भते अचलतपसाम् एकः पाकः प्रसूनशरासन प्रतिभटमनोहारी
नारीकुलैकशिखामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिं चाभाः तमः परिपन्थिनः कुचभरणताः कुर्युर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्ची भाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिस्तापिं च श्रीप्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्ची लीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुः मे कुरङ्गविलोचनाः कुसुमविशिखारारातेः अक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानाम् अरुन्तुदशेखराः नयनसरणेर्नेदीयांसः कदा अनुभवन्ति मे तरुणजलदश्यामाः शम्भोर्तपः फलविभ्रमाः अचरममिषुं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने चङ्क्रम् एहं कियन्तम् अनेहसं कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदरं भरिः तरुणकरुणे तन्द्रा शून्ये तरङ्गयलोचने नमति मयि ते किं चेद् काञ्चीपुरी मणिदीपिके मुनिजनमनः पेटी रत्नं स्फुरत्करुणा नटी विहरणकला गेहं काञ्चीपुरी मणिभूषणं जगति महतो मोह व्याधेर्नृणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भतां मुनिजनमनोधाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितटप्राग् भाराय अक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन त्रितयसरसा क्रीडा सौधाङ्गणाय नमो नमः मरकतरुचां प्रेत्या देशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिधेः सुचरितफलं काञ्ची भाजो जनस्य पचेलिमं हिमशिखरिणो वंशस्य एकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानदी सखितावके सरसकवितोन्मेषः पूषा सतां समुदं चितः प्रतिभटमहाप्रौढ प्रोद्यत्कवित्वकुमुद्वतीं नयति तरसा निद्रा मुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटी निकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु धिषणा पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्री पात्रीवतंसितकुन्तलां जगति शमितस्तम्भां कम्पानदीनिलयाम् असौ श्रयति हि गलत् तन्द्रा चन्द्रावतं सधर्मिणीं परिमलपरीपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैधीभावं शशिनि अरुणातपम् अपि च जनयन् कम्बोर्लक्ष्मीम् अनम्बुनि कोऽप्यसौ
कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयितुर्वामोत् सङ्गस्थले नरसज्ञया सरसकविता भाजां काञ्चीपुरोदरसीमया तटपरिसरैर्निहाराद्रेर्वचोभिरकृत्रिमैः किमिव न तुलाम् अस्मत् चेतो महेश्वरि गाहते नयनयुगळीम् आस्माकीनां कदा नु फले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशाना घनस्तननमृताः सुकृतविभवाः प्रांचः काञ्चीवतं सधुरं धराः मनसि जयसः पारम्पर्यं मरन्दझरी सुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं मत्कं चक्षुर्मनीषि मनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्पुरस्कुरुते कदा शिथिलिततमो लीलां नीलारविन्दविलोचनां दहनविलसत्फालां श्रीकामकोटिम् उपास्महे करधृतलसच्छूलां कालारिचित्तहरां परां मनसि जकृपालीलां लोलालकामलिके क्षणां कलालीलाशाला कविकुलवचः कैरववनी शरज्योत्स्नाधारा ससधरसि सुश्लाघ्यमुकुटी पुनीतेन कम्पा पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी नमस्तान्नम्रेभ्यः स्तनगरिमगर्वेण गुरुणा ददानेभ्यः चूडाभरणम् अमृतस्यन्दिशिशिरं सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरिते यशो व्यापारेभ्यः सुकृतविभवेभ्यो रतिपतेः असूयन्ती काचेद् मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ती चरणनखचन्द्रां सुपटलैः तमोमुद्रां विद्रावयतो मम काञ्ची निलयना हरोत्सङ्ग श्रीमद् मणिगृहमहादीपकलिका अनाद्यन्ता काचेद् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ती स्वयमहो गलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीः स्मितरुचिषुतुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्याम् आनम्रा स्तबकयतु मे काङ्क्षिततरुं दृशाम् ऐशानीनां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणी कृपणधिषणानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका परा काञ्चीलीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषां विषमशरवीरध्वजपटी सखी कम्पानद्याः पदहसितपाथो जयुगळी पुराणी पायान्नः पुरमथन साम्राज्यपदवी दरिद्राणामध्ये दरदलिततापिञ्च सुषमाः स्तनाभोगः क्लान्ताः तरुणहरिणाङ्काङ्कितकचाः हराधीना नाना विबुधमुकुटीचुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते
वरीवर्तुस्थेमा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणात्ते कामाक्षी भ्रमरसुषमासि क्षणगुरुः कटाक्षव्याक्षेपः मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सदिद्वीची नीचीकरण पटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरहस्तान्मम रुजां प्रचारस्ते कम्पातट विहृतिसम्पादिनि दृशोः इमां याचनाम् ऊरीकुरु सपदि दूरीकुरु तमः परीपाकं मत्कं सपदि बुधलोकं च नय माम् उदं चन्ती काञ्ची नगरनिलये त्वत्करुणया समृद्धा वाग्धाटी परिहसितमाध्वी कवयताम् उपादत्ते मार प्रतिभटजटाजूटमुकुटी कुटीरोल्लासिन्याः शतमखतटिन्या जयपटीं श्रियं विद्यां दद्याद् जननि नमतां कीर्तिम् अमितां सुपुत्रान् प्रादत्ते तव झटिति कामाक्षि करुणा त्रिलोक्याम् आधिक्यं त्रिपुरपरिपन्थि प्रणयिनी प्रणामस्त्वत्पादे शमितदुरिते किं न कुरुते मनः स्तम्भं स्तम्भं गमयद् उपकम्पं प्रणमतां सदा लोलं नीलं चिकुरजितलोलम्बनिकरं गिरां दूरं स्मेरं धृतशशिकिशोरं पशुपतेः दृशां योग्यं भोग्यं तुहिनगिरिभाग्यं विजयते घनश्यामान् कामान्तक महिषि कामाक्षि मधुरान् दृशां पातान् एतान् अमृतजलसीतान् अनुपमान् भवोत्पाते भीते मयि वितरनाथे दृढभवन् मनः शोके मूके हिमगिरिपताके करुणया नतानां मन्दानां भवनिगळबन्धाकुलधियां महान्ध्यं वृन्दानाम् अभिलषितसन्तानलतिकां चरन्तीं कम्पायाः तटभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यं स्मरमथ न जीवातु कलिकां पराविद्या हृद्या श्रितमदनविद्यामरकथा प्रभानीला लीला परवसितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहं ताख्यामत्कं कबलयति हा हन्तहरिणी हठात् संविद्रूपं हरमहिषि सस्यां कुरम् असौ कटाक्षव्याक्षेप प्रकटहरिपाषाणपटलैः इमाम् उच्चैरुच्चाटय झटिति कामाक्षि कृपया बुधे वा मूके वा तव पतति यस्मिन् क्षणम् असौ कटाक्षः कामाक्षी प्रकटजडिमक्षोदपटिमा कथं कारं नास्मै करमुकुलचूडालमुकुटाः नमो वाकं ब्रूयुः नमुचि परिपन्थि प्रभृतयः प्रतीचीं पश्यामः प्रकटरुचि नीवारकमणि प्रभासध्रीचीनां प्रदलितषडाधारकमलां चरन्तीं सौषुम्ने पथि परपदेन्दुप्रविगलत् सुधा आर्द्रां कामाक्षीं परिणतपरं ज्योतिरुदयां जम्भाराती प्रभृतिमुकुटीः पादयोः पीठयन्ती गुम्फान् वाचां कविजनकृतान् स्वैरम् आरामयन्ती चम्पालक्ष्मीं मणिगणरुचा
पाटलैः प्रापयन्ती कम्पातीरे कविपरिषदां जृम्भते भाग्यसीमा चन्द्रापीडां चतुरवदनां चञ्चला अपाङ्गलीलां कुन्दस्मेरां कुचभरनतां कुन्तलोद्धूतभृङ्गां मारारातेर्मदनशिखिनं मांसलं दीपयन्तीं कामाक्षीं तां कविकुलगिरां कल्पवल्लीम् उपासे कालाम्बोध प्रखरसुषमां कान्तिभिस्तर्जयन्ती काल्याणानाम् उदयसरणिः कल्पवल्ली कवीनां कन्दर्पारेः प्रियसहचरी कल्मषाणां निहन्त्री काञ्चीदेशं तिलकयति सा कापि कारुण्यसीमा ऊरीकुर्वन् पुरसिजतटे चातुरीं भूधराणां पाथोजानां नयनयुगले पारिपन्थ्यं वितन्वन् कम्पातीरे विहरति रुचा मोघयन् मेघशैलीं कोकद्वेषं शिरसि कलयन् कोऽपि विद्याविशेषः काञ्चीलीला परिचयवती कापि तापिं च लक्ष्मीः जाड्यारण्ये हुतवः शिखा जन्मभूमिः कृपायाः माकन्दश्रीर्मधुरकविता चातुरी कोकिलानां मार्गे भूयान् मम नयनयोः मान्मथी कापि विद्या सेतुर्मातः मरकतमयः भक्तिभाजां भवाब्धौ लीलालोला कुवलयमयी मान्मथी वैजयन्ती काञ्चीभूषा पशुपतिदृशां कापि कालाञ्जनाळी मत्कं दुःखं शिथिलयतु ते मञ्जुळापाङ्गमाला व्यावृण्वानाः कुवलयदल प्रक्रिया वैरमुद्रां व्याकुर्वाणा मनसिज महाराजसाम्राज्यलक्ष्मीं काञ्चीलीला विहृतिरसिके काङ्क्षितं नः क्रियासुः बन्धच्छेदे तव नियमिनां बद्धदीक्षाः कटाक्षाः कालाम्बोधे शशिरुचिदलं कैतकं दर्शयन्ती मध्ये सौदामिनी मधुलिहां मालिकां राजयन्ती हंसारावं विकचकमले मञ्जुम् उल्लासयन्ती कम्पातीरे विलसति नवा कापि कारुण्यलक्ष्मीः चित्रं चित्रं निजमृदुतया भर्त्सयन् पल्लवाळीं पुंसां कामान् भुवि च नियतं पूरयन् पुण्यभाजां जातः शैलान् न तु जलनिधेः स्वैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवं कोऽपि चिन्तामणिर्मे ताम्राम्भोजं जलदनिकटे तत्र बन्धूकपुष्पं तस्मिन् मल्ली कुसुमसुषमां तत्र वीणानिनादं व्यावृण्वाना सुकृतलहरी कापि काञ्चीनगर्याम् ऐशानीसा कलयति तराम् ऐन्द्रजालं विलासम् आहारांशं त्रिदशदशदशाम् आश्रये चातकानाम् आकाशोपर्यपि च कलयन् आलयं तुङ्गम् येषां कम्पातीरे विहरति तरां कामधेनुः कवीनां मन्दस्मेरो मदननिगम प्रक्रिया सम्प्रदायः आर्द्रीभूतैरविरलकृपैर् आत्तलीलाविलासैः आस्थापूर्णैरधिकचपलैर् अञ्चिताम्भोजशिल्पैः कान्तैर्लक्ष्मी ललितभवनैर् कान्तिकैवल्यसारैः कास्मल्यं नः कबलयतु सा कामकोटिकटाक्षैः आधून्वन्त्यै तरलनयनैर् आङ्गजीं वैजयन्तीं
ఆనందిన్యై నిజపదజుషాం ఆత్తకాంచీపురాయై ఆస్మాకీనం హృదయం అఖిలైర్ ఆగమానాం ప్రపంచైః ఆరాధ్యాయై స్పృహయతి తరాం ఆదిమాయై జనన్యై దూరం వాచాం త్రిదశ సదసాం దుఃఖసింధోర్తరిత్రం మోహక్ష్వేళ క్షితిరుహవనే క్రూరధారం కుఠారం కంపాతీర ప్రణయికవిభిः వర్ణితోద్యచ్చరిత్రం శాంత్యై సేవే సకల విపదాం శాంకరం తత్కళత్రం ఖండీకృత్య ప్రకృతికుటిలం కల్మషం ప్రాతిభశ్రీ శుండీరత్వం నిజపదజుషాం శూన్యతంద్రం దిశంతి తుండీరాఖ్యే మహతి విషయే స్వర్ణవృష్టిప్రదాత్రీ చండీదేవీ కలయతి రతిం చంద్రచూడాలచూళీ ఏన ఖ్యాతో భవతి సగృహీ పూరుషో మేరుధన్వా యదృక్కోణే మదన నిగమ ప్రాభవంబో భవీతి యత్ప్రీత్యైవ త్రిజగద్ అధిపో జృంభతే కిం పచానః కంపాతీరే సజయతి మహాన్ కశ్చిదోజో విశేషః ధన్యా ధన్యా గతిరిహ గిరాం దేవి కామాక్షి యన్మే నింద్యాం భింద్యాత్ సపది జడతాం కల్మషాద్ ఉన్మిషంతీం సాధ్వీ మాధ్వీ రసమధురతా భంజినీ మంజురీతిః వాణీ వేణీ జటితి వృణుతాత్ స్వర్ధుని స్పర్ధిని మాం యస్యా వాటీ హృదయ కమలం కౌసుమీ యోగభాజాం యస్యాః పీఠీ సతత శిశిరా సీకరైర్మాకరందైః యస్యాః పేటీ శృతి పరిచలన్ మౌళిరత్నస్య కాంచీ సా మే సోమాభరణ మహిషి సాధయేత్ కాంక్షితాని ఏకా మాతా సకల జగతాం ఈయుషి ధ్యానముద్రాం ఏకాం రాధీశ్వర చరణయోః ఏకతానాం సమింధే తాటంకోద్యద్ మణిగణరుచా తామ్రకర్ణ ప్రదేశ కారుణ్యశ్రీ స్తవకిత తనుః తాపసీ కాపి బాలా దంతాదంతి ప్రకటనకరీ దంతిభిర్మందయానైః మందారాణాం మదపరిణతిం మథ్నతి మందహాసైః అంకూరాభ్యాం మనసి జతరోః అంకితో రాఃకుచాభ్యాం అంతః కాంచి స్ఫురతి జగతాం ఆదిమా కాపి మాతా త్ర్యంబక కుటుంబినీం త్రిపుర సుందరీం ఇందిరాం పుళిందపతి సుందరీం త్రిపుర భైరవీం భారతీం మతంగ కుల నాయికాం మహిషమర్దనీం మాతృకాం భణంతి విబుధోత్తమ విహృతిమేవ కామాక్షితే మహాముని మనోనటీ మహితరమ్య కంపాతటీ కుటీరక విహారిణి కుటిల బోధ సంహారిణి సదా భవతు కామిని సకల దేహినాం స్వామిని కృపాతిశయ కింకరీ మమ విభూతయే శాంకరీ జడాః ప్రకృతి నిర్ధనాః జన విలోచనారుంతుదాః నరాః జనని వీక్షణం క్షణం అవాప్య కామాక్షితే వచస్సు మధుమాధురీం ప్రకటయంతి పౌరందరీ విభూతిషు విడంబనాం వపుషి మాన్మథీం ప్రక్రియాం ఘనస్తన తటస్ఫుట స్ఫురిత కంచుళీ చంచలీ కృత త్రిపుర శాసన సుజనశీలితోపాసన దృశోః సరణిమస్నుతే మమ కదాను కాంచీపురే పరాపరమయోగినాం
मनसि चित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरी निरूढकरुणाझरी निखिललोकरक्षाकरी मनःपथदवीयसी मदनशासनप्रेयसी महागुणगरीयसी मम दृशोऽस्तु नेदीयसी धनेन न रमामहे कलजनाद् न सेवामहे न चापलमयामहे भवभयाद् न दूयामहे स्थिरां तनुमहेतरां मनसि किं च काञ्चीरता स्मरान्तककुटुम्बिनी चरणपल्लवोपासनां सुराः परिजना वपुर्मनसि जाय वैरायते त्रिविष्टपनितम्बिनी कुचतटी च केळीगिरिः गिरः सुरभयो वयः तरुणिमा दरिद्रस्य वा कटाक्षशरणौ क्षणं निपतितस्य कामाक्षिते पवित्रय जगत्त्रयी विबुधबोधजीवातुभिः पुरत्रय विमर्दिनः पुलककञ्चुलीदायिभिः भवक्षयविचक्षणैः व्यसनमोक्षणैर्वीक्षणैः निरक्षरशिरोमणिं करुणयैव कामाक्षि मां कदा कलितखेलनाः करुणयैव काञ्चीपुरे कलाय मुकुलद्विषः शुभकदम्बपूर्णाङ्कुराः पयोधरभरालसाः कविजनेषु ते बन्धुराः पचेलिमकृपारसाः परिपतन्ति मार्गे दृशोः असोध्यम् अचलोद्भवं हृदयनन्दनं देहिनाम् अनर्घम् अधिकाञ्चितत् किमपि रत्नमुद्द्योतते अनेन समलङ्कृता जयति शङ्कर अङ्कस्थली कदास्य मम मानसं व्रजति पेटिका विभ्रमं परा अमृतझरी प्लुता जयति नित्यम् अन्तश्चरी भुवाम् अपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहमहं मतिर्मनसि भातु माहेश्वरी तमो विपिनधाविनं सततमेव काञ्चीपुरे विहाररसिका परा परमसंविदुर्वीरुहे कटाक्षनिगलैर्दृढं हृदयदुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरिसीमन्तिनी त्वमेव सति चण्डिका त्वमसि देवि चामुण्डिका त्वमेव परमातृका त्वमपि योगिनी रूपिणी त्वमेव किल शाम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिजगदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालिनी प्रातिभा पदात्रि परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनी त्रिपदसङ्गिनी त्रिक्षणे त्रिशक्तिमयि वीक्षणं मयि निधेहि कामाक्षिते मनोमधुकरोत्सवं विदधति मनीषाजुषां स्वयं प्रभव वैखरी विपिनवीथिकालम्बिनी अहो शिशिरिता कृपा मधुरसेन कम्पातटे चराचरविधायिनी चलति कापि चिन्मञ्जरी कलावति कलाभृतो मुकुटसीम्नि लीलावति स्पृहावति महेश्वरे भुवनमोहने भास्वति प्रभावति रमे सदा महितरूपशोभावति त्वरावति परे सतां गुरुकृपाम्बुधारावति त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव खरकोपया नयनपावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते चराचर जगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं
परापरमयीं सदा दशदिशां निशाहर्मयीं परां सततसन्मयीं मनसि चिन्मयीं शीलये जय जगदम्बिके हरकुटुम्बिनि वक्त्ररुचा जितशरदम्बुजे घनविडम्बिनि केशरुचा परमवलम्बनं कुरु सदा पररूपधरे मम गतसंविदो जडिमडम्बरताण्डविनः भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनि कम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयि पाशच्छेदहस्ते नमस्ते वणत्काञ्ची काञ्चीपुरमणिविपञ्ची लयझरी शिरः कम्पा वसतिरनुकम्पा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटनसाक्षी विहरतात् समरविजयकोटी साधकानन्दधाटी मृदुगुणपरिपेटी मुख्यकादम्बवाटी मुनिनुतपरिपाटी मोहिताजण्डकोटी परमशिववधूटी पातु मां कामकोटी इमं परवरप्रदं प्रकृतिपेशलं पावनं परापरचिदाकृति प्रकटनप्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन् अम्बिकां जपैरलमलं मखैरधिकदेहसंशोषणैः इति स्तुतिशतकं सम्पूर्णम्।